अथ श्रीमद् आदिशङ्कराचार्य विरचिता आनन्दलहरी तृतीयश्लोकः। अवित्या नामन्तस्तिमिरामिहिरदीपानगरी जडानं चैतन्यस्तबक मकरन्दश्रुतीक्षरी धरित्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां द्रंष्ट्रां मुररिपु वराहस्य भवति। हे मातः, ज्ञानहीनजनानाम् अन्तर अज्ञानन्धकारं दूरीकरणाय भवति सूर्यदीपस्य नगरी जडानां चैतन्यरूपपुष्पगुच्छं मकरन्दक्षरणस्य प्रवाहः। दरिद्राणां कृते चिन्तामणिमाला जन्ममृत्युमयसंसारसागरस्य निमग्नजनान् उत्थाराय भवति सुरासुररीपुवराहस्य दन्ततुल्या भवति। अन्तरज्ञानं स्वाभाविकजडता दारिद्र्यसंसारभयदूरीकरणाय परमेश्वर्याः आत्यन्तिकसामर्थ्य अत्र वर्णितम् अस्ति। अत्र अविद्यानां सप्तः अविद्याविशिष्टानाम् इति यथार्थज्ञानं नास्ति इति वक्तुम् अस्मान् पतिष्यति। सूर्यः उदितसन् स्वभावत अन्धकारं दूरीकरोति, अस्ते गते पुनः अन्धकारः सर्वत्र ग्रासयति। परन्तु सूर्यनिवासनगरी निरन्तरम् आलकत्वरा उद्भासितम्। अविद्याग्रस्तजनानाम् अन्तरान्धकारं दूरीकर्तुं भगवतीं सूर्यदीपस्य नगरीरूपेण कल्पना क्रियते। इदम् एकं काल्पनिकं रूपकम्, अत एव भगवतीं हृदि स्थापयमानानां जनानाम् अज्ञानन्धकार ऐकान्तिकभावेन विनष्ट भवति इति अर्थः कर्तुं पार्यते। चिन्तामणिमन्त्रजपेन अपि समस्तकामनायाः परिपूर्णं भवति इति सुप्रसिद्धिः वर्तते। वराह अवतारधारी विष्णुः स्वदन्तेन पृथिवीम् उद्धारितवान्। संसारसागरनिमग्नजनान् उत्थारयितुं देवीं वराहरूपी विष्णुः दन्तेन सह तुलयति। इमं श्लोकं कैश्चन टीकाकारैः पादपंशुवर्णनभावेन व्याख्या क्रियते। वन्दे श्रीगुरुपरम्पराम्। ओ